श्रीविष्णुरक्षास्तोत्रम् अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। ऊरो त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम। पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात्। पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः। ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः। आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशो समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम्। प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः। श्रीविष्णुशतनामस्तोत्रम् नारद उवाच। ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच। एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं
प्रगृह्य रक्ष्मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष्मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष्मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते करशीरांग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरा रक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरम् नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययम् नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः श्रीविष्णुपञ्जरस्तोत्रम्
पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते करशीराङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरारक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रं नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं
हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते करशीराङ् सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरारक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं
जनार्दनं हरिकृष्णं श्रीवक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते करशीराङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरारक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ओरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः
वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादश पञ्जरं प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्ष्यं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते करशीराङ्ग सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरारक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः
ऊरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन
मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षीराङ् सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरारक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनं प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामि तद्युते
यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षीराङ् सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरा रक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ओरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणं
ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायण सहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षीराङ् सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरा रक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ओरो त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूत वेतालग्रह राक्षसात् पुनर्नियसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हरधृग्विष्णुः पद्मकिञ्जलसन्निभः आग्नेय्यामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्रे तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशो समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चिद् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्रर्गेष्वेवं विधिर्मतः श्रीविष्णुशतनामस्तोत्रम् नारद उवाच ॐ वासुदेवं हृषीकेशं वामनं जलशायिनं जनार्दनं हरिकृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिंहं नरकान्तकम् अव्यक्तं शाश्वतं विष्णुमनन्तमजमव्ययं नारायणं गदाध्यक्षं गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यज्ञेशं यज्ञवाहकं
चक्रपाणिं गदापाणिं शङ्खपाणिं नरोत्तमं वैकुण्ठं दुष्टदमनं भूगर्भं पीतवाससं त्रिविक्रमं त्रिकालज्ञं त्रिमूर्तिं नन्दिकेश्वरं रामं रामं हयग्रीवं भीमं रौद्रं भवोद्भवं श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधं दामोदरं दमोपेतं केशवं केशसूदनं वरेण्यं वरदं विष्णुमानन्दं वसुदेवजं हिरण्यरेतसं दीप्तं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतं हिरण्यतनुसङ्काशं सूर्यायुतसमप्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितं सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखं ज्ञानमकूटस्थमचलं ज्ञानदं परमं प्रभुं योगीशं योगनिष्णातं योगिनं योगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नाम शतं दिव्यं वैष्णवं खलु पापहं व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स भवेद् वैष्णवो नरः सर्वपापविशुद्धात्मा विष्णुसायुज्यमाप्नुयात् चान्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागे भवेन्नरः अश्वमेधायुतं पुण्यं फलं प्राप्नोति मानवः। श्रीविष्णुपञ्जरस्तोत्रम् पुलस्त्य उवाच एतानि ते मयोक्तानि व्रतान्युक्तानि कामभिः प्रवक्ष्याम्यधुना त्वेतद् वैष्णवं पञ्जरं शुभं नमो नमस्ते गोविन्द चक्रं गृह्य सुदर्शनम् प्राच्यां रक्षस्व मां विष्णो त्वामहं शरणं गतः गदां कौमोदकीं गृह्य पद्मनाभामितद्युते यां रक्षस्व मां विष्णो त्वामहं शरणं गतः हलमादाय सौनन्दं नमस्ते पुरुषोत्तम प्रतीच्यां रक्ष मे विष्णो भवन्तं शरणं गतः मुसलं शातनं गृह्य पुण्डरीकाक्ष रक्ष माम् उत्तरस्यां जगन्नाथ भवन्तं शरणं गतः शारङ्गमादाय च धनुरस्त्रं नारायणं हरे नमस्ते रक्ष रक्षोघ्न ऐशान्यां शरणं गतः पाञ्चजन्यमहाशङ्ख मन्त्रबोध्यं च पङ्कजं प्रगृह्य रक्ष मां विष्णो आग्नेय्यां यज्ञसूकर चर्मसूर्यशतं गृह्य खड्गं चन्द्रमसं तथा नैऋत्यां मां च रक्षस्व दिव्यमूर्ते नृकेसरीन् वैजयन्तीं प्रगृह्य त्वं श्रीवत्सं कण्ठभूषणं वायव्यां रक्ष मां देव अश्वशीर्ष नमोऽस्तु ते वैनतेयं समारुह्य अन्तरिक्षे जनार्दन मां त्वं रक्षाजित सदा नमस्ते त्वत्पराजित विशालाक्षं समारुह्य रक्ष मां त्वं रसातले अकूपारो नमस्तुभ्यं महामोह नमोऽस्तु ते कर्षीराङ् सर्वेषु तथाष्टबाहुपञ्जरं कृत्वा रक्षस्व मां देव नमस्ते पुरुषोत्तम एतदुक्तं भगवता वैष्णवं पञ्जरं महत पुरा रक्षार्थमीशेन कात्याजन्ये द्विजोत्तम नाशयामास या तत्र दानवं महिषासुरं नमरं रक्तबीजं च तथान्यान् सुरकण्टकान्